ॐ आपातालनभस्थलं त्रिभुवनं ब्रह्माण्डमौलेश्वरात् ज्योतिष्पाटिकलिङ्गमौलिविलसात् ऊर्णेन्दुरागामृतैः अश्रौकावृतमेषमेव मनिषं रुद्रानुवाकान् पठन् ध्याये दीप्तितशुद्धये धृतपदं विप्रो विषञ्चेच्छिवम् ॐ ब्रह्माण्डं व्याप्तदेहायमभसितुरुचिरा पाशपाना भुजङ्गैः कण्ठे कालाकबर्दा किरीटिचरुचिरा छन्दकोदण्डहस्ताम् अक्षारुद्राक्षमाला प्रकटितविभवा शम्भवा मूर्तिभेदा रुद्राक्षं रुद्रसूक्तं प्रकटितविभवान् न प्रयच्छन्तु सौख्यम् ॐ प्रालेयामलबिन्दुकुन्दधवलं गोक्षीरफेन प्रभम् भस्माभ्यं गमनं गदेहदमनं ज्वालावलीलोचनम् ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिपरैरभ्यर्चितं योगिभिर्वन्देऽहं शकलं कलं करहितं स्थाणोर्मुखं पश्चिममुखध्यानम् ॐ गौरं कुङ्कुमपिञ्जरं शुतिलकं व्यापाण्डुगल्लस्थलं भ्रुविक्षेपकटाक्षवीक्षलसत् संसिक्तवर्णोत्पलं स्निग्धं बिम्बफलीधरं प्रहसितं नीलालकालं कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं रहस्योत्तरम् उत्तरमुखध्यानम् ॐ कालाभ्रमराञ्जनाचलनिभं व्यावृत्तिपिङ्गे क्षणा मर्धे द्वन्द्वयनिःसृतां सुदर्शनं प्रोद्भिन्नदृष्ट्राकुरम् शार्पप्रौतकपालशुक्तिशकलं व्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य जटिलं भ्रूभङ्गरौद्रं मुखम् दक्षिणमुखध्यानम् ॐ संवर्ताग्नितडित्प्रतप्तकनकं संसिद्धतेजोरुणं गम्भीरस्मितनिःसृतोग्रदशनं प्रोद्भासिताभ्राधरम् ॐ बालेन्दुधृतिलोलपिङ्गजटला भारप्रबद्धोरगं वन्दे शुद्धशुरासुरैश्च निमितं पूर्वं मुखं शूलिनः पूर्वमुखध्यानम् ॐ व्यक्ताव्यक्तगुणोत्तरं सुवदनं षड्विंशतत्वाधिकं तस्माद्दुर्ध्वजवक्रमक्षयमिति ध्येयं सदा योगिभिः वन्दे तामसवर्जितेन मनसा सूक्ष्माजसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खं व्यापि तेजोमयम् इत्यूर्ध्ववक्त्रध्यानं विना भस्मा त्रिपुण्डेन विना रुद्राक्षमालया पूजितोऽपि महादेवो न स्यात् तस्य फलप्रदः तस्मात् मृदापि कर्तव्यं ललाटे वै त्रिपुण्ड्रकम् ॐ हुं नमः इति रुद्राक्षान् प्रत्येकम् अभिमन्त्र्य मालां धारयेदित्युक्तं तत्रैव पूजाधिकारार्थं पञ्चाक्षरजप उक्तस्तत्रैव भविष्ये महापातकयुक्तो वा मन्त्रस्यास्य जपे यथा
अधिकारी भवेत् सर्वम् इति देवो ब्रवीत् शिवः। षड्षष्ठी नीलसूक्तं च पुनः षोडशमेव च एष ते द्वे नमस्ते द्वे न तं विद्वयमेव च मेदुष्टमेदि चत्वारि वयं च वसुसंख्यया शतरुद्री समाख्याता युजुर्वेदेन भाषिता वेद वेदाद्दिरामाश्च राम रामाद्वकैकका द्वौ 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 मन्त्रौ पृथक् प्रोक्तौ नमके चमके तथा इत्येव पाठः समीचीनम्। ॐ इति ध्यात्वा मानसोपचारैः सम्पूज्य ॐ हरि ॐ माच्छन्दः प्रमाच्छन्दः प्रधिमाच्छन्दो अश्रीवायुश्छन्दः पंगतिश्छन्दो उष्णिकछन्दो बृहतिच्छन्दो नुष्टुप्छन्दो विराट्छन्दो गायत्रीच्छन्दस्तुष्टुप्छन्दो जगतिच्छन्दः पृथिवीच्छन्दो अन्तरिक्षच्छन्दो द्यौश्छन्दः समाश्छन्दो नक्षत्राणि छन्दो वाक्छन्दो मानश्छन्दः प्रागिश्छन्दो विरण्यं छन्दो गौश्छन्दो जाश्छन्दो स्वच्छन्दः प्राणाय स्वाहा पाणाय स्वाहा व्यानाय स्वाहा अम्बे अम्बिकै बालिकै नमः नयति कश्चन सदस्य स्वकाः सुभद्रिकाङ्गां पीलवासिनीं गणानन्त्वः गणपतिघ्नौ ववामहे प्रियानन्त्वा प्रियपतिघ्नौ ववामहे निधीनन्त्वा निधिपतिघ्नौ ववामहे वशो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्रे दिष्टभुजागत्या सह ब्रैतृष्णीहा काकुब्सूचिभिः शम्यन्तु त्वा द्विपदाब्जाश्च तुक्पदास्त्रिपदाब्जाश्च खड्पदाः विच्छन्दाब्जाश्च सच्छन्दाः सूचिभिः शम्यन्तु त्वा सस्तौमाः सहच्छन्दसः व्रतः सह प्रमारेखयः सप्तदैव्याः पूर्वेखां पन्थां मनुदृश्य धीरान्वाले वीरैरत्यो नरस्मिन् जयाग्रदौ दूरमुदैति दैवं ददु सुप्तस्य तथैवैति दूरङ्गमञ्जौति खञ्जौतिरैकन्तन्मयि मनः शिवसङ्कल्पमस्तु येन कर्मण्यपशौ मनीखिणौ यज्ञे कृण्वन्तद्विदते क्षुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मयि मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतश्च ज्योतिरन्तिरन्तरमृतं प्रजासु यस्मान्नरते किञ्चन कर्म क्रियते तन्मयि मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविद्युत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्ताहोता तन्मयि मनः शिवसङ्कल्पमस्तु यस्मिन् रजः श्यामयजोग्मुखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिन् चित्तगं सर्वमौतं प्रजानां तन्मयि मनः शिवसङ्कल्पमस्तु सुखारथिरश्वाः निवजन्मनुष्यां नैनीयते भिषुर्वाजिनैव हृद्प्रदिष्टं जदजिरञ्जविष्ठं तन्मयि मनः शिवसङ्कल्पमस्तु। ॐ इति श्रीरुद्रजाप्ये प्रथमोऽध्यायः।
ॐ सहस्राशीरेखा पुरुषा सहस्राक्षदास्रपान् शवो मिघ्नौ सर्वतस्पृत्वात्यादिष्टड्डसाङ्गुलम् पुरुषैवेदग्नौ सर्वं यद्भूतं यच्च भाव्यम् उदाम्रतद्वश्येशानौ यदन्दैनातिरोहति एतावानस्य महिमा तौज्यायांश्च पुरुषा पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वौ दैत्यपुरुषः पादोष्यैहावत्पुनः तदौ विक्ष्व्यग्रामस्सासनानशने अभि तदौ विराडजायदविराजौ वदिपुरुषः शयादौ अद्यर्ज्यदपश्चाद्भूमिमथौ पुरः तस्मादग्न्याः सर्वहूता सम्प्रतं प्रखदाज्यम् पशुस्ताञ्जग्रे वायव्यानारण्याग्राम्याश्च ये तस्मादग्न्याः सर्वहूतर च शामानि जग्निरे छन्दाग्निषि जग्निरे तस्माद्यजुस्तस्माद्दजायत तस्मादश्वाजायन्त जेके चोभयादतः गावो हजग्निरे तस्माज्जाता अजावयः तञ्जज्ञं वारायि प्रोक्षन् पुरुषं जातमग्रतः तेन देवायजन्त साध्यारगयश्च ये यत्पुरुषं व्यददोः कतिधाव्यकल्पयन् मुखं किं स्यासीत् किं बाहु किमूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरू तदस्य जद्विष्या पद्व्याग्निशूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्रद्वायश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षघ्नौ शीर्ष्णोद्यो समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकाङ्गकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वशं दोष्याशीराज्यं ग्रीकमैदमः शरद्दवेः सप्तास्यासन् परिधाय स्त्री सप्तसमितः कृताः देवा यद्यज्ञं तन्वान् अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः शजन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्प्रत पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमेति तन्मर्तिष्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महन्तमहदित्यवर्णं तमसा परस्तात् तमेव विदित्वादिमृत्युमेति नाम्न्यः पन्थः विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यः तपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ॐ श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् कृष्णन्निघाणं मयिघाण सर्वलोकं मयिघाणः ॐ श्रीरुद्रौ जाप्ये द्वितीयोऽध्यायः ॐ आशौ शिशानौ वृषभौ
शङ्क्रन्दनौ निमिखैकवीरा शतघ्नौ सेनाजयस्साकमिन्द्रः शङ्क्रन्दनेन निमिखेन जिष्णुना जुत्कारेण दुश्च्यवनेन जिष्णुना तानिन्द्रेण जयत तत्सहध्वं युधौ नरायिकुवस्तैन वृष्णा सायिकुवस्तैः शनिघङ्घिभिर्वशीशग्गौ सृष्टा सायुधा इन्दरो गणेन शग्गौ सृष्टाजस्तोमपाबाौ सर्द्युग्रधन्वा प्रतिहिताभिरस्ताम् बृहस्पति परिदीयारदे नरक्षो वा मित्राङ्गपबाधमानः प्रभञ्जन्सेनाः प्रमृणौ युधाययन् अस्माकमिद्यवितारधानाम् बलविज्ञायस्तवीरः प्रवीरः शश्वन्वाजीशमानौग्रः अभिवीरौ अभिशत्वासहौ याजैत्रमिन्द्ररथमातिष्ठगोवित गोद्रविदं रुद्रबाहुं जयन्तमज्मप्रमृणन्तमौजसा इमघौ शजातानुवीरद्वमिन्द्रघौ शखायो अनुषघौ रभध्वम् अभिगोत्राणि शागाः मानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रदनाघाडेद्योस्माकग्गौ सेनावतु प्रस्थो इन्द्राशान्देदा बृहस्पतिर्दक्षिणा जज्ञः पुरयितु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतौ यन्त्वग्रम् इन्द्रस्य विष्णौ वरुणस्य राज्ञादित्यानां मरुदाग्निसर्दौग्रम् महामनसां भुवनच्यवाणां गौखो देवानां जयतामुदस्तान् उद्धरेखाय मघवन्नायुधान्युस्तत्त्वानां मामकानां मनाघ्नुषि उर्वत्रहन्वाजिनां वाजिनां निद्रदानां जायतां जन्तु गोखाः अस्माकमिन्द्राः समृद्धै गुद्वजैवस्माकं जायिकावस्था जयन्तु अस्माकं वीरा उत्तरे भवन्तस्माङ्गुदेवावतावेखो अमीखाञ्चित्तं प्रतिलोभयन्ति ग्रहाणाङ्गानि वै परैः अभिप्रेहि निर्दारिस्तुशोकैरन्धेन मित्रास्तमसा सचन्ताम् अवदृष्टा परापद सर्वे ब्रह्मशग्गंशिते गच्छामित्रान् प्रपद्यस्व मामीखाङ्कञ्चनौच्छिकाः प्रेता जयता नर इन्दरो व शर्म गच्छतु उग्राव शन्तु बाहवौ न दृख्या यथा शतौ असौ जाशेना मरुतः परेघामव्यैतेन औजदा पर्दमानाम् ताङ्गौ वदतमशापव्रतेन यथामीखान्नन्यौ अन्यन्यजानन् यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदिति शर्म यच्छतु विश्वाः शर्म यच्छतु मर्महणिते वर्मणाच्छादयामि सौमस्माराजामृतेनानुस्ताम् पुरोर्वरीयो वरुणस्ते कृणोतु जयं तन्त्वानुदेवा मदन्तो ॐ श्रीरुद्रजाप्ये तृतीयोऽध्यायः ॐ विभ्राट बृहस्पतिवधु सौम्यं मध्वायुर्दज्ञपदावविर्हुतं पादजूतो जो अभिरक्षतत्वमाना प्रजाः पुपौकपुरुधाद्विराजति उदुत्यञ्जातवेदसन्देवं वहन्ति कैतवादृशे विश्वाय सूर्यम् येनापावकचक्षसा पुरण्यन्तञ्जनाङ्गनु त्वं वरुण पश्यसि दैव्या रुद्रजुवागदघं रथेन सूर्यत्वजा मध्वाजिग्निघं शमञ्जाधे तं प्रत्नधायं वै नश्चित्रं देवानां
तं प्रज्ञदा पूर्वधा विश्वदै मधा ज्येष्ठदा तं बारायिकदग्स्वर्विदं प्रतीचीनं व्रजनन्दौ वसै धुनिमा सुञ्जयन्तमनुयाशु वर्धसे अयं वै निश्चोदयत्कृष्णिगर्भाज्यौ तर्जरायौ रजसौ विमाने इममपाग्नुसङ्गमे सूर्यस्य शेषं न विप्रामतिभिरिहन्ति चित्रं देवानाम् उदघादनी कञ्चक्षुर्मित्रस्य वरुणस्याग्नेः अपराद्या वा पृथिवीयं दर्क्षग्नौ सूर्यात्मा जगतस्तस्थोकश्च आनयिडा प्रविददेषु विश्वां नरा शविता देवयेतु अपि यथा जुवानौ मत्सदानौ विश्वं जगदपि पित्वे मनीखा यद्यकच्चवृत्रहं नुदगा अपि सूर्य सर्वन्तानिन्द्रते वशे तारणिर्विश्वधरशतोज्यौ तिक्रदसि सूर्यौ विश्वमाभाशिरोचनम् तत्सूर्यस्य देवत्वं तन्माहित्वं मद्याकृतौर्विदग्धं संजधारौ यदेदयुक्तहरिदासादस्ताद्दाद्रात्रीवासस्तनुते शिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते रूपस्ते अनन्तमन्युद्रसदृश्यपाय कृष्णमन्युद्धरिता संभरन्ति मन्माङ्गसी सूर्यबलादित्यमहाङ्गसी मस्ते शतो महिमापनस्य तेद्धा देवमाङ्गसी वर्सूर्यस्रवशामाङ्गसी शत्रा देवमाङ्गसी मन्ना देवानामसुर्यः पुरोहितो विभुज्योतिरदाभ्यं शायन्तैव सूर्यं विश्वेनेन्द्रस्य भक्षतौ वशूनि जाते जनमानौ जदा प्रतिभागं नदीधिमः अद्या देवाः उदिता सूर्यस्य निरघौ वशापि प्रदा निरवद्यात् तन्नौ मित्रौ वरुणौ मामहं तामदितिः सिन्धुः पृथिवी उदद्योः आकृष्णेन रजदा वर्तमानौ निवेशयं नमृतं मृत्युं च हिरण्येन शविता रथेना देवो जाति भुवनानि पश्यन् ॐ श्रीरुद्रजाप्ये चतुर्थोऽध्यायः। ॐ नमस्ते रुद्रमन्याभावतौ दायिघावै नमः बाहुभ्यामुददै नमः यादै रुद्रशिवादनुरघौरापापकाशिनी तया नस्तन्वा सन्तमया गिरिशन्ता विजागशी जामिखं गिरिशन्तास्ते विवर्ग्यस्तवे शिवाङ्गिरित्रदां कुरुमाज्ञंसि पुरुषं जगदं शिवे नवजसत्वा गिरिसाक्षावदामसि यथा न सर्वमिज्जगद यक्ष्मघं सुमना शतो अध्यवौ चदधिवक्ता प्रथमौ दैव्यौ विखगम् ऐंश्च सर्वाञ्जं भयं सर्वाश्च जातु धाम्यौ धराचि परशुवौ असौ जस्ताम्रौ वरुणौ तमब्रो सुमङ्गलः जय जय नघं रुद्राभिदौ दिक्षुस्त्रिताः सहस्रसौ वैखाग्मुहैडैमहे असौजौ वसर्पति नीलग्रीवौ विलो विदाः उदैनङ्गौ पा अदृशं नदृशन्नुदार्जः सदृष्टौ मृडयादिनाम् नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथो जयस्य सत्वानौ हन्तेभ्यो करन्नमः प्रमुञ्च धन्वानस्त्वमुभयो राज्ञोर्ज्ञां
याश्च ते अस्थायिखवः पराता भगवो वपौ विजयन्दनो कवर्दिनो विशल्यो बाणवाङ्गुतौ अनैशं नश्य जायिखवावृष्य निखङ्गदे या देहिर्मी दृष्टमस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्माया परिभुजौ परिते धन्वनो हेतिरस्मान् वृणक्तविश्वतः अधौ जैखोदिस्तवारे यस्मिन् निधेहितम् आवदत्यधनुष्ट्वग्गं सहस्राक्षसदे खुदे निशीर्य शल्याणां मुखा शिवौ न सुमना भवौ नमस्तायुधाय नातताय विष्णवे उभाभ्यां नुदते नमो बाहुभ्यां तव धन्वने मानौ महान्तमुतमानौ वर्भकं मानौक्षन्तमुतमानौक्षितं मानौवधीपितरं मोदमातरं मानः प्रियास्तन्वो रुद्ररीरिखा नानस्तोगे तनये मान आयुखि मानो गोकुमानो अश्वे खुरीरिखा मानो वीरां रुद्रभामिनो वधीरे अविक्मन्तः शदमित्वा हवामहे नमो हिरण्यमाहवेशे नान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शग्मिञ्जराय त्विखीमते पथीनां पतये नमो नमो रोहरिकेशाय पवीतिने पुष्टानां पतये नमो नमो बब्लुषाय व्याधिनिन्नानां पतये नमो नमो भवष्यहेत्यै जगदां पतये नमो नमो रुद्राय तदायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय खदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दायते पत्तीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः शहमानाय निव्याधिनाव्याधिनीनां पतये नमो नमो निहङ्गिणे ककुभायस्ते नानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिन इखुधिमते तस्कराणां पतये नमो नमः स्रगाभ्यो जिगाघ्मुषद्भ्यो मुष्णदां पतये नमो नमो श्रीमद्भ्यो नक्तञ्जरद्भ्यो विक्रन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इकुमद्भ्यो धन्वाभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयश्चभ्यो सिद्ध्यश्च वो नमो नमो विसृजभ्यो विद्भ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः शयानेभ्य आशीनेभ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः शभाभ्यो शभापतिभ्यश्च वो नमो नमो
स्वेभ्यो स्वपतिभिश्चवो नमो नमः आव्याधिनीभ्यो विविध्यन्तिभ्यश्चवो नमो नमः उगणाभ्यस्तृग्गौ आदिभ्यश्चवो नमो नमो गणेभ्यो गणपतिभ्यश्चवो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्चवो नमो नमो ग्रस्सेभ्यो ग्रस्सपतिभ्यश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः शेनाभ्यः शेनादिभ्यश्चवो नमो नमो रथभ्यो वरथेभ्यश्चवो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्चवो नमो नमो महद्भ्यो अर्भकेभ्यश्चवो नमः नमस्तक्षभ्यो रथकारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्महरेभ्यश्चवो नमो नमो निखादेभ्यः पुञ्जिष्टेभ्यश्चवो नमो नमः श्वानेभ्यो मृगेभ्यश्चवो नमो नमः श्वभ्यः श्वपतिभ्यश्चवो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीजुष्टमाय जय कुमदे च नमो रस्वाय च वारस्वाय च वामनाय च नमो व्रते च बर्हीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्र्याय च शिव्याय च नमो ऊर्म्याय च वश्व शाम्याय च नमो नाधेयाय च द्वीप्याय च नमो ज्येष्ठ्याय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्न्याय च नमः सौभ्याय च प्रतिसृजाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय जावशाम्याय च नमो वर्जाय च खल्याय च नमो वन्याय च क्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुखेण यजाशुरधाय च नमः शूराय चावभेदिने च नमो बिल्मिने च गवचिने च नमो वर्मिणे च बरूधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे च खुदिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च शुधन्वने च नमः स्तुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नाधेयाय च वैशम्दाय च नमः ऊप्याय च वट्याय च नमो विद्र्याय च तप्याय च नमो मेघ्याय यज विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमो उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशे हरिकेभ्यो नमस्ताराय ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थ्याय च कुल्याय च नमः शक्याय च भेन्याय च नमः शिखत्याय च प्रवाह्याय च नमः
किग्गौ शिलाय च कक्षयणाय च नमः कपर्दिने च पुलस्ताय च नमः हिरण्याय च प्रपृथ्याय च नमो वर्ज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेज्याय च नमो नृद्याय च निवेग्याय च नमः काट्याय च गब्बरिष्ठाय च नमः शुक्याय च हर्त्याय च नमः पाग्गुसव्याय च रजस्याय च नमो लोप्याय चोल्लप्याय च नमः ऊर्व्याय च शूर्व्याय च नमः वर्णाय च वर्णसदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः इखुकृभ्यो धनुकृभ्यश्च वो नमो नमो वः किरीगेभ्यो देवानाग्निहृदयेभ्यो नमो विच्छिन्नवत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रं नीललोहिता आशां प्रजानां मेघां पशूनां भैर्मारों मोचना किञ्जना ममत इमा रुद्राय तवसे कपर्दिने क्षद्वीराय प्रभरामहे मतिः यथा सामसद्विपदे चतुष्पदे विश्वं तुष्टं ग्रामे अस्मिन्ननातुरं यादे रुद्रशिवा तनु शिवा विश्वा वेखजी शिवा रुद्रस्य वेखजी दयानो मृडजीवसे पारिणो रुद्रस्य हेतुर्वृणक्तु परित्वैकस्य दुर्मतिरेगायोः अवस्थिरामगवद्भ्यस्तानुक्वामि दुस्तोकायतनयाय मृड मेजुष्टमसि वतमसि वो नः सुमना भव परमे वृक्ष आयुधं निधाय कृतं वशान आचर पिनाकं बिभ्रदागहि ओविकीरुद्रविलोहितनमस्ते अस्तु भगवः जास्ते सहस्रग्नौ हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रदो बह्वोस्तव हेतया तासामीशानो भगवः पराचीनामुखाकृते असङ्ख्याता सहस्राणि जय रुद्रादिभूम्यां तेघाग्निसहस्रयोजनैव धन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवाधि तेघाग्निसहस्रयोजनैव धन्वानि तन्मसि नीलग्रीवाः सितिकण्ठादिवग्घौ रुद्रा उपस्थिताः तेघाग्निसहस्रयोजनैव धन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः शर्वादक्षमाचराः तेघाग्निसहस्रयोजनैव धन्वानि तन्मसि जय वृक्षे कुशक्पिञ्जरा नीलग्रीवाद्विलोहिताः तेघाग्निसहस्रयोजनैव धन्वानि तन्मसि ये भूतानाम् अधिपतयो विशिखाशः कपर्दिनः तेघाग्निसहस्रयोजनैव धन्वानि तन्मसि ये पथां पतिरक्षय ये लभ्रदायुर्युधः तेघाग्निसहस्रयोजनैव धन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रगास्तानि खङ्गिणः तेघाग्निसहस्रयोजनैव धन्वानि तन्मसि जैन्नैकुविद्यन्ति पात्रे कुपिबतो जनान् तेघाग्निसहस्रयोजनैव धन्वानि तन्मसि जैदावन्तश्च भूयाग्निश्च दिशो रुद्राविदस्तिरे तेघाग्निसहस्रयोजनैव धन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि जैखाम्बरखमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोद्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मौ यश्च नो द्वेष्टितमे खाञ्जम्भै दद्मः
नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जेखां वातैखवः तेभ्यो 10 प्राचीर् 10 दक्षिणा 10 प्रतीचीर् 10 10 तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मौ यश्च नो द्वेष्टितमै खाञ्जम्भै दद्मः नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां ये खामन्नमिखवः तेभ्यो 10 प्राचीर् 10 दक्षिणा 10 प्रतीचीर् 10 10 तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मौ यश्च नो द्वेष्टितमै खाञ्जम्भै दद्मः इति रुद्रजाप्ये पंचमोऽध्यायः। ॐ नमस्ते रुद्रमन्यवहुतौ दैखवे नमः भाव्यां मुदते नमः या ते रुद्रशिवा तनूरघोरा पापगाशिनी तया नस्तन्वा सन्तमया गिरिशं दाभिजाकशी यामिघं गिरिशं दास्ते विवर्यस्तवै शिवाङ्गिरित्रदां कुरुमाघंसीः पुरुखं जगद शिवै नभजदत्वा गिरिदच्छवदामसि यथा नः सर्वं जगदयक्ष्मघं सुमनाशतम् अद्यवौ चदविभक्ता प्रथमौ दैव्यौ विगगा अहिंश्च सर्वाञ्जं भयं सर्वाश्च जातु धाम्यौ धराचीः पराशुवौ असौ जस्ताम्रौ अरुण उत बभ्रो सुमङ्गलः जय जैनघ्नौ रुद्रा नबितौ दिक्षुश्रिताः सहस्रसौ वैघाग्मुहैडैमये असौ जौ वसर्पति नीलग्रीवौ विलौ इदाउतैनङ्गौ पादृशं न दृशन्नुदार्जः सदृष्टौ मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुघे अथो जेयस्य सत्त्वानौ हन्तेभ्यौ करं नमः प्रमुञ्च धन्वनस्त्वमुभयौ राज्ञौर्ज्यां याश्च ते अस्तैकवः परादा भगवौ वपौ विजयन्दनौ कवर्दिनौ विशल्यौ बाणवाङ्गुद अनेशं नश्यजायिखवा पुरुष्य निखङ्गदिः या ते धर्मी दुष्टमास्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजौ परिते धन्मनो हेतिर्स्मान् वृणक्तविश्वतः अथो जैखुदिस्तवारे यस्मन्निदेहितम् अवतत्यधनुष्वग्गं सहस्राक्षशदे खुदे निशीर्य शल्याणां मुखा शिवौ न सुमना भव नमस्त आयुधायानातदाय विष्णवे तुभाभ्यां मुदते नमो भाव्यां तव धन्मने मानौ महं तमुतमानौ वर्भकं मान उक्षं तमुतमान उक्षितं मानौ वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोगे तनये मान आयुखि मानौ गोखुमानौ वस्वै कुरीरिखः मानौ वीरान् रुद्रभाविनौ अधीरै अविक्मन्ता शतमित्वा हवामहे ॐ मेघते रुद्रभाग रुद्रभागसहस्रस्नाम्बिकया तञ्जुगुस्वस्वाहैखते रुद्रभाग आगुस्ते पशुः आवरुद्रमदीमय्यवदेवं त्र्यम्बकं यधानो वस्य सुस्कर्द्यधानः श्रेयसस्कर्द्यधानो व्यवसायात् नमस्ते रुद्रमन्यवहुतौ दैखवे नमः बाहुभ्यां मुतते नमः या ते रुद्रशिवा तनु रघोरा पापगाशिनी तया नस्तन्वा सन्दमया गिरिशन्ताभिजाकशी नतं विदाथ जयिमा जजानन्युद्युक्माकमन्तरं बभूव नीहारेण प्रावृता जल्प्या चाशुत्रप उक्थसासश्चरन्ति
विश्वकर्माद्यजनिष्ठदेव आदिर्गन्धर्वो अभवद्वितीयः तृतीयः पिता जनितौ खदीनामपाङ्गर्भव्यदधात् पुत्रा मीदुष्टमशिवदमशिवो नाशुमना भव परमे वृक्ष आयुधं निधाय कृतं वशान आचर पिनाक्यं बिभ्रदागहि विगिर्द्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रज्ञो एतयोन्यमस्मन्निव पन्तुताः सहस्राणि सहस्रशो भगवस्तव हेतया तासामीशानौ भगवः पराचीना मुखाकृते असंख्याता सहस्राणि ते रुद्रा अधिभूम्यां रेखाग्निसहस्रयो जनेव धन्वानि तन्मसि वयज्ञो सोमव्रते तव मनस्तनो क्षुब्रतः प्रजावन्तः शचेमहि एकते रुद्रभागः सहस्राम्बिकया तञ्जुगस्वस्वाहैखते रुद्रभाग आगुस्ते पशुः अवरुद्रमदीमय्यवदेवं त्र्यम्बकं यथानो वस्य सुस्कर्द्यधानः श्रेयसुस्कर्द्यधानो व्यवसाययात् भेखजमसि भेखजङ्गविश्वाय पुरुखाय भेखजं सुखं मेखाय मैख्यै त्र्यम्बकं यजामहे सुगन्धं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मर्त्योर्मुक्षीयमामृतान् त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावशं ते नमः परो मुजवतोति अवततधन्वा पिनाकावश कृत्तिवाशा हिग्गं शन्ना शिवोति त्रायुखं यमदग्नेः कश्यपश्चित्रायुखं जद्देवे कुत्रायुखं तन्नो अस्तु त्रायुखं शिवो नामाशिष्वदिस्ते पिता नमस्ते अस्तु मामायिग्गंसीः निवर्तयाम्यायुखें नद्याय प्रजननाय रायस्तौखा सुप्रजास्वाय सुवीर्याय इमा रुद्राय दवसे कपर्दिने क्षद्वीराय प्रभरामहे मती यदा सामसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् ननातुरम् उग्रश्च भीमश्च द्वान्तश्च धुनिश्च सासद्वांश्चाभियुग्वा च विक्षिपस्वाहा अग्निग्गौ हृदयेना सनिग्गौ हृदयाग्रेण पशुपतिं कृष्णहृदये नाभवं जज्ञा सर्वं मनस्ताभ्यामीशानं मन्युना महादेवमन्तः परशव्येनोग्रं देवद्वष्टुना वनिष्ठुना वसिष्ठानो शृङ्गेनिकोश्याभ्याम् उग्रं लोहितेन मित्रगं सौवर्त्येन रुद्रं दौर्वर्त्येनेन्द्रं प्रकीडेन मरुतो बलेन शाद्यां प्रमुदा भविष्यकण्ड्यगं रुद्रस्यान्तः पार्श्वं महादेवस्य कृच्छवस्य वनिष्ठो पशुपतेः पुरी तद श्रीरुद्राध्याये षष्ठोऽध्यायः। ॐ बाजश्चामे प्रसवश्चामे प्रायादिश्चामे प्रासीदिश्चामे धीदिश्चामे क्रतुश्चामे श्वारश्चामे श्लोकश्चामे श्रवश्चामे श्रुतिश्चामे ज्योतिश्चामे स्वश्चामे यज्ञेन कल्पन्ताम् प्राणश्चामे पानश्चामे व्यानश्चामे सुश्चामे चित्तं चाम आधीतं चामे
वाक्चामे मानश्चामे चक्षश्चामे श्रोत्रं चामे दक्षश्चामे बलं चामे यज्ञेन कल्पन्ताम् ओजश्चामे शाश्चाम आत्मा चामे तानुश्चामे शर्म चामे वर्म चामेङ्गा नीचामे स्थीनि चामे पारोघोंखी चामे शरीरा नीचम आयुश्चामे जरा चामे यज्ञेन कल्पन्ताम् ज्येष्ठियं चाम आधिपत्यं चामे मन्युश्चामे भामश्चामे मश्चामे भश्चामे जेमा चामे महिमा चामे वरिमा चामे प्रतिमा चामे वारखीमा चामे द्राघीमा चामे वृद्धं चामे वृद्धिश्चामे यज्ञेन कल्पन्ताम् क्षतियं चामे श्रद्धा चामे जगच्चामे धानं चामे विश्वं चामे महश्चामे क्रीडा चामे मोदश्चामे जातं चामे जानिख्यामानं चामे सूक्तं चामे सुकृतं चामे यज्ञेन कल्पन्ताम् रेतं चामे मृतं चामे यक्ष्मं चामे नामायच्चामे जीवातुश्चामे दीर्घायुत्वं चामे नामितरं चामे धायं चामे सुखं चामे शयानं चामे सुखाश्चामे सुदीनं चामे यज्ञेन कल्पन्ताम् यन्ता चामे धर्ता चामे क्षेमश्चामे धृतिश्चामे विश्वं चामे महश्चामे संविच्चामे यातरं चामे शुश्चामे प्राशुश्चामे क्षीरं चामे लायश्चामे यज्ञेन कल्पन्ताम् शंचामे मायश्चामे प्रियं चामे नुकामश्चामे कामश्चामे सौमानाधश्चामे भागश्चामे द्रावीणं चामे भद्रं चामे श्रेयश्चामे वासीयश्चामे यशश्चामे यज्ञेन कल्पन्ताम् ऊर्चामे शून्रता चामे पायश्चामे रसश्चामे घृतं चामे मधु चामे शगदिश्चामे शापीतिश्चामे क्रैखश्चामे वृष्टिश्चामे जैतरं चाम औद्भिद्यं चामे यज्ञेन कल्पन्ताम्
रायश्चामे रायश्चामे पुष्टं चामे पुष्टिश्चामे विभुचामे प्रभुचामे पूर्णं चामे पूर्णतारं चामे कुयवं चामे क्षतं चामे नं चामे क्षुश्चामे जगन्ये न कल्पन्तां वित्तं चामे वैद्यं चामे भूतं चामे भविष्यच्चामे शौघं चामे शौपथ्यं चाम रद्धं चामारधश्चामे क्लप्तं चामे क्लप्तिश्चामे मादिश्चामे सुमादिश्चामे जगन्येन कल्पन्तां व्रीहयश्चामे जावाश्चामे माखाश्चामे तिलाश्चामे मुद्गाश्चामे खल्लवाश्चामे प्रियङ्गवश्चामे नावश्चामे श्यामा काश्चामे नीवा काश्चामे गोधूमाश्चामे मशूराश्चामे यज्ञेन कल्पन्ताम् अस्मा चामे मृत्तिका चामे गिरायश्चामे पर्वताश्चामे शिखराश्चामे वनस्पतयश्चामे हिरण्यं चामे यश्चामे श्यामं चामे लोहं चामे शीशं चामे त्रपुचामे जगन्येन कल्पन्ताम् अग्निश्चाम आपश्चामे विरुधश्चाम औषधायश्चामे कृष्णपच्याश्चामे कृष्णपच्याश्चामे ग्राम्याश्चामे पशव आरण्याश्चामे वित्तं चामे वित्तिश्चामे भूतं चामे भूतिश्चामे यज्ञेन कल्पन्ताम् वसुचामा वसतिवसुचामे वसतिश्चामे कर्म चामे शक्तिश्चामेऽर्थश्चाम एमश्चाम इत्याचामे गतिश्चामे यज्ञेन कल्पन्ताम् अग्निश्चाम इन्द्रश्चामे सोमश्चाम इन्द्रश्चामे सविता चाम इन्द्रश्चामे सरस्वती चाम इन्द्रश्चामे ऊखा चाम इन्द्रश्चामे बृहस्पतिश्चाम इन्द्रश्चामे यज्ञेन कल्पन्ताम् मित्रश्चाम इन्द्रश्चामे वरुणश्चाम इन्द्रश्चामे धाता चाम इन्द्रश्चामे त्वष्टा चाम इन्द्रश्चामे मारुतश्चाम इन्द्रश्चामे विश्वे चामे देवा इन्द्रश्चामे यज्ञेन कल्पन्ताम् पृथिवी चाम इन्द्रश्चामे तारिक्षं चाम इन्द्रश्चामे द्यौश्चाम इन्द्रश्चामे समाश्चाम इन्द्रश्चामे नक्षत्राणि चाम इन्द्रश्चामे दिशश्चाम इन्द्रश्चामे यज्ञेन कल्पन्ताम् अग्गंसुश्चामे रश्मिश्चामे दाव्यश्चामे धीपादिश्चाम उपागंसुश्चामे तर्जामश्चाम ऐन्द्र वायवश्चामे
मैत्रावरुणश्चाम आश्विनश्चामै प्रतिप्रस्थानश्चामै शुक्रश्चामै मन्धी चामै यज्ञेन कल्पन्ताम् आग्रयणश्चामै वैश्वदेवश्चामै ध्रुवश्चामै वैश्वानरश्चाम ऐन्द्राग्नश्चामै महावैश्वदेवश्चामै मारुत्वतीयाश्चामै निकैवल्यश्चामै सावित्रश्चामै सारस्वतश्चामै पाक्नीवादश्चामै हार्यौजानश्चामै यज्ञेन कल्पन्ताम् सूरश्चामै चामसाश्चामै वायव्या नीचामै द्रौणकालासश्चामै ग्रावाणश्चामै दीखावाणै चामै ऊतभृच्चाम आधावनीयश्चामै वेदिश्चामै बारायश्चामै वव्रतश्चामै श्वागाकारश्चामै यज्ञेन कल्पन्ताम् अग्निश्चामै घर्मश्चामैर्कश्चामै सूर्यश्चामै प्राणश्चामै स्वामेदश्चामै पृथिवी चामै दिदिश्चामै द्यौश्चामैङ्गुलायः चत्वारयो दिदश्चामै यज्ञेन कल्पन्ताम् व्रतञ्चामारतावश्चामै तापश्चामै संवत्सरश्चामै होरात्रै उर्वृष्टिवै बृहद्रथं तरे चामै यज्ञेन कल्पन्ताम् एका चामै तिस्रश्चामै पञ्चचामै सप्तचामै नवचाम एकादशचामै त्रयोदशचामै पञ्चदशचामै सप्तदशचामै नवदशचाम एकविघ्नं साधिश्चाम एकविघ्नं साधिश्चामै त्रयोः विघ्नं साधिश्चामै त्रयोः विघ्नं साधिश्चामै पञ्चविघ्नं साधिश्चामै पञ्चविघ्नं साधिश्चामै सप्तविघ्नं साधिश्चामै सप्तविघ्नं साधिश्चामै नवविघ्नं साधिश्चामै नवविघ्नं साधिश्चाम एकत्रिघ्नं षष्ठ्याम एकत्रिघ्नं षष्ठ्यामै त्रयस्त्रिघ्नं षष्ठ्यामै यज्ञेन कल्पन्ताम् चतुस्रश्चामै ष्टौ द्वादशचामै षोडशचामै विघ्नं साधिश्चामै विघ्नं साधिश्चामै चातुर्विघ्नं साधिश्चामै चातुर्विघ्नं साधिश्चामै अष्टाविघ्नं साधिश्चामै अष्टाविघ्नं साधिश्चामै द्वात्रिघ्नं षष्ठ्यामै द्वात्रिघ्नं षष्ठ्यामै खर्त्रिघ्नं षष्ठ्यामै खर्त्रिघ्नं षष्ठ्यामै चत्वारिघ्नं षष्ठ्यामै चत्वारिघ्नं षष्ठ्यामै चतुश्चत्वारिघ्नं षष्ठ्यामै चतुश्चत्वारिघ्नं षष्ठ्यामै अष्टाचत्वारिघ्नं षष्ठ्यामै यज्ञेन कल्पन्ताम् त्रयविश्चामै त्रयवीचामै द्वितीयवार्चामै द्वितीयौहीचामै पञ्चाविश्चामै पञ्चावीचामै त्रिवदश्चामै त्रिवसाश्चामै तुर्जवार्चामै तुर्जौहीचामै यज्ञेन कल्पन्ताम् पष्टवार्चामै पष्टौहीचामौक्षाचामै वशाचामरेखापश्चामै वेहश्चामै नड्वांश्चामै धेनुश्चामै यज्ञेन कल्पन्ताम् वाजाय स्वाहा प्रशवाय स्वाहा पीजाय स्वाहा प्रतवे स्वाहा वशवे स्वाहा हर्पतये स्वाहाम्नै मुग्धाय स्वाहा मुग्धाय वै नग्गंसिनाय स्वाहा विनग्गंसिनान्त्यायनाय स्वाहान्त्याय भौवनाय स्वाहा
भुवनस्य पतये स्वाहा धीपतये स्वाहा प्रजापतये स्वाहा इयं दैनं मित्राय जन्तासि यमन ऊर्जित्वा पृष्टित्वा प्रजानन्त्वा धीपत्याय आयुर्जग्न्येन कल्पतां प्राणो जग्न्येन कल्पतां चक्षुर्जग्न्येन कल्पताग्निश्रोत्रं जग्न्येन कल्पतां वाग्जग्न्येन कल्पतां मनो जग्न्येन कल्पताम् आत्मा जग्न्येन कल्पतां ब्रह्मा जग्न्येन कल्पतां ज्योतिर्जग्न्येन कल्पताग्निस्वर्जग्न्येन कल्पतां पृष्ठं जग्न्येन कल्पतां जग्न्यो जग्न्येन कल्पतां स्तोमश्च यजुश्च रक्षसाम च बृहच्च रथान्तरं च स्वर्देवा अघन्मामृता अभूम प्रजापतेः प्रजाभूमभ्यै स्वाहा ॐ श्रीरुद्रजाप्ये सप्तमोऽध्यायः ॐ रचं वाचं प्रपद्यै मनौ यजोः प्रपद्यै शाम प्राणां प्रपद्यै चक्षुः श्रोत्रं प्रपद्यै वागौ सहोजौ मयि प्राणापानौ जन्मै छिद्रं चक्षुभौ हृदयस्य मनसो वातित्रणं बृहस्पतिर्मै तद्ददातु षण्णो भवतु भुवनस्य स्पतिः ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ कायानश्चित्रा भुवदूति सदा व्रतः सखाम् कया सजिष्टया व्रता कस्मा सत्यो मदानां मघ्नौ स्तौमस्तदन्तसः दृढाचिदारुजेवशु अभिखुणः सखीनामविताचरित्रीणां शतं भवास्यूतिभिः कयास्तन्नौत्यः विप्रमन्दसे व्रखन् कयास्तौ त्रिभ्य आभरौ इन्द्रौ विश्वस्य राजतीं शन्नौ स्तुतिपदे शञ्जतुपदे शन्नौ मित्रः शन्वरुणः शन्नौ भवत्यर्जमा शन्न इन्द्रौ बृहस्पतिः शन्नौ विष्णुरुक्रमः शन्नौ वातः पवदाग्नुसन्नस्ततो सूर्यः शन्नः कनकृदेवः प्रजन्यौ अभिवरखतो अहानिशं धवन्तु नः शग्नौ रात्रिः प्रतिधीयतां शन्न इन्द्राग्नि भवदामवोभिः शन्न इन्द्राः वरुणारातहव्या शन्न इन्द्रा पूखणाद्वाजसातौ शमिन्द्रा सोम सुविदाय संयोः शन्नो वे वीरभिष्टय आपो भवन्तु पीतये संयोरविश्रवन्तु नः शौना पृथिविनौ भवान् अक्षराणि वेशनी यक्षाणः शर्मशप्रधा आपौ इष्टामयो भुवस्तानौर्जै दधातनं महीरणाय चक्षसे यौ वः शिवतमौ रसस्तस्य भाजयते हनः उषदीरिव मातरः कृष्णः रङ्गमामवो यशिक्षयाय जिन्वधम् आवौ जन यथा जनः द्यौः शान्तिरन्तरिक्षघ्नौ शान्तिः पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञौ शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि प्रदेदग्नौ हमामित्रस्य मा चक्षुगा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुगा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुगा समीक्षामहे प्रदेदग्नौ हमाज्योक्ते चन्द्रसि जीव्या संयोक्ते चन्द्रसि जीव्याशं नमस्ते हर्षे शौचिके नमस्ते अस्त्वर्जिके
अन्यते अस्मत्तपन्तु हैतयः पावको अस्मभ्युग्गौ शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैक्नवे नमस्ते भगवन्नस्तु यतः स्वसमीयसे यतो यतः शमीयसे ततो नो अभयं कुरु शं नः गुरुप्रजाभ्यो वयं नः पशुभ्यः सुमित्रियान् आपौषधयः शन्तु दुर्मित्रियास्तस्मै शन्तु योष्मन् द्वेष्टियं जब्दयन् विक्मः तच्चक्षुर्दैवहितं दूरस्थात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतघ्नौ शृणुयाम शरदः शतं ब्रवाम शरदः शतमदीना श्याम शरदः शतं भूविश्च शरदः शतान् ॐ श्रीरुद्रजाप्ये अष्टमोऽध्यायः ॐ स्वस्ति नो इन्द्रो वृद्धश्रवाम् स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठानेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पायाः पृथिव्यां पायाओषधि खुपयो दिव्यं तारिक्षै पायोधाः पायस्वती प्रदिशः शन्तौ मह्यम् ॐ विष्णौ प्रणादामसि विष्णोः स्तब्धेस्थौ विष्णोः शूरसि विष्णोः ध्रुवौषि वैष्णवमासि विष्णवे त्वा ॐ अग्निर्देवताः वातौ देवता सूर्यो देवता चन्द्रमः देवता वशवो देवता रुद्रा देवता आदित्याः देवता मरुतो देवता विश्वे देवाः देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता चत्वारि शृङ्गा त्रयोऽस्य पादा द्वे शीरके सप्तस्ताशोऽस्य त्रिधा बद्धौ रखभौ द्रौरवीतिमहो देवो मर्त्यान् आविवेश ॐ नमः शम्भव यचमयो भव यच नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च ॐ आदितिर्द्यौरादितिरन्तरिक्षमदितिर्माता शापिता शापुत्राः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् दीर्घायुत्वाय बलाय वर्चसे सुप्रजास्वाय ससाधो जीव शरदः शतम् ॐ द्यौः शान्तिरन्तरिक्षगौ शान्तिः पृथिवी शान्तिरापो शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञौ शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि इति स्वस्ति प्रार्थना श्रीरस्तो कल्याणमस्तो शुभं भूयात् ॐ कृष्णै नरजसा वर्धमानो निवेशयन्नमृतं मृत्युञ्च हिरण्ययेन सविता रथेन देवो त्रिभुवनानि पश्यन् ॐ सूर्याय नमः ॐ इमं देवा असपत्नघ्नौ सुभद्रं महते क्षत्राय महते ज्येष्ठ्याय महते जानराज्ञा येन्द्रस्येन्द्रियाय इमा मामुख्या पुत्रा मामुख्यै पुत्रामस्यै
विषये खवोमि राजा सोमोऽस्माकं ब्राह्मणानाग्नुराजा। ॐ चन्द्राय नमः। ॐ अग्निर्मूर्धादिवः काकुत्पतिः पृथिव्या अयम् अपाग्नुरेदाग्नुषिजन्वती। ॐ भौमाय नमः। ॐ उद्बुद्धिष्याग्ने प्रतिजाग्रहित्वा मिष्टापूर्ति शग्गं स्रजे धामयञ्च अस्मिन् सदस्ते अद्युक्तरस्मिन् विश्वे देवा यजमानश्च सीदत। ॐ बुधाय नमः। ॐ बृहस्पते अतियदर्जो अर्हाद्युमद्विभा तिक्रतुमज्जनेखो यद्वीदयच्छवशरत प्रजा ततदस्मा सुद्रवीणं देहि चित्रम्। ॐ बृहस्पते नमः। ॐ मन्नात् परिश्रुतो रसं ब्रह्मणाद्यपिबत क्षत्रं पयः सोमं प्रजापतिः वेदेन सत्यमिन्द्रियं निपानग्नो शुक्रमन्दश इन्द्रस्येन्द्रियमिदं पयोमृतं मधु। ॐ शुक्राय नमः। ॐ शं नो देवीरविष्टय आपो भवन्तु पीतये संजोरविश्रवन्तु नः। ॐ शनैश्चराय नमः। ॐ काण्डात् प्ररोहन्ति परुगा परुगस्परी एवानो दूर्वे प्रतनुसहस्रेण शतेन च। ॐ राहवे नमः। ॐ केतं कृण्वन्न केतयवे पेशों मर्जा अपेशसे सामुखद्विरजाय धाः। ॐ केतवे नमः। ॐ अग्नेर्जनित्रमसि व्रगणोस्तौर्वश्यायुरसि पुरूर्वाशी गायत्रेण त्वा छन्दसा मन्थामि त्रैष्टुभेन त्वा छन्दसा मन्थामि जागतेन त्वा छन्दसा मन्थामि। ॐ बुद्धाय नमः। ॐ श्री शुभं भवतु कल्याणमस्तु। ॐ श्री ॐ श्री ॐ श्री शिवार्ती। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। ॐ जय गंगाधर हर शिव जय गिरिजाधीश शिव जय गौरीनाथ त्वं मां पालय नित्यं त्वं मां पालय शम्भो कृपया जगदीश। ॐ हर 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 महादेव। कैलासे गिरिशिखरे कल्पद्रुमविपणे शिवकल्पद्रुमविपणे गुञ्जति मधुकरपुञ्जे गुञ्जति मधुकरपुञ्जे कुञ्जवने गणे कौकिलकूजति खेलितहंसावलिललितां शिवहंसावलिललिता रचयति कलाकलापं रचयति कलाकलापं नृत्यति मुदशयिता। ॐ हर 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 महादेव। तस्मिन् ललितसुदेशे शालामणिरत्ने
मणिरचिता शिवशालामणिरचिता तन्मध्ये हरनिकटे तन्मध्ये शिवनिकटे गौरी मुदसहिता क्रीडां रचयति भूषां रञ्जति निजमीशं शिवरञ्जत निजमीशम् इन्द्रादिकशुरसेवित ब्रह्मादिकशुरसेवित प्रणमति ते शीर्षम् ॐ हर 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 महादेव विबुधवधोर्बहु नृत्यति हृदये मुदसहिता शिवहृदये मुदसहिता किन्नर गायन कुरुते किन्नर गायन कुरुते सप्तस्वरसहिता धिनकत थै थै धिनकत मृदङ्ग वादयते शिव मृदङ्ग वादयते क्वण क्वण ललिता वेणु क्वण क्वण ललिता वेणु मधुरं नादयते ॐ हर हर महादेव ऋण ऋण चरणे रचयति नूपरमुज्ज्वलितं शिवनूपुरमुज्ज्वलितं चक्रावर्ते भ्रमयति चक्रावर्ते भ्रमयति कुरुते तां धिकतां तां तां लुप चुप तालं नादयते शिवतालं नादयते अङ्गुष्ठाङ्गुलीनादम् अङ्गुष्ठाङ्गुलीनादं लास्यकथां कुरुते ॐ हर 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 महादेव कर्पूरद्युति गौरं पञ्चाननसहितं शिव पञ्चाननसहितं त्रिनयन शशिधर मौली त्रिनयन शशिधर मौलिर्विषधर कण्ठयुतं सुन्दर झटा कलापं पावकयुतभालं शिव पावक शशिभालं डमरू त्रिशूलपिनाकं डमरू त्रिशूलपिनाकं करद्रत कन्द्रकपालम् ॐ हर हर महादेव शङ्खं निदानं कृत्वा जल्लरिनादयते शिव जल्लरिनादयते नीराजयते ब्रह्मा नीराजयते विष्णुर्वेदरचां पठते इति मृदुचरण सरोजं हृदि कमले धृतवान् शिवहृदि कमले धृत्वा अवलोकयति महेशं शिवलोकयति सुरेशम् ईशं यभिनत्वा ॐ हर हर महादेव रुण्डे रचयति मालां पन्नगमुपवीतं शिवपन्नगमुपवीतं वामविभागे गिरिजा वामविभागे गौरी रूपम् अतिललितं सुन्दर सकल शरीरे कृतभस्माभरणं शिवकृतभस्माभरणम् इति वृषभध्वजरूपं हर शिव शङ्कर रूपं तापत्रयहरणम् ॐ हर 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 महादेव ध्यानं नारदि समये हृदयेति कृत्वा शिवहृदयेति कृत्वा रामं त्रिजटानाथं शम्भुं त्रिजटानाथं ईशं यभिनत्वा सङ्गीतमेवं प्रतिदिन पठनं यः कुरुते शिवपठनं यः कुरुते शिवसायुज्यं गच्छति हर्षायुज्यं गच्छति भक्त्या यः शृणुते ॐ हर हर महादेव जय गंगाधर हर शिव जय गिरिजाधीश शिव जय गौरीनाथ त्वं मां पालय नित्यं त्वं मां पालय शम्भो कृपया जगदीश ॐ हर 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 महादेव नमामि
निर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपम् अजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहं निराकार ओङ्कारमूलं तुरीयं गिराज्ञानगौतितमीशं गिरीशं करालं महाकालकालं कृपालं गुणागारसंसारपारं नतोऽहं तुषाराद्रिशङ्काशगौरं गम्भीरं मनोभूतकोटिप्रवासी शरीरं स्पृङ्नो विकल्लो निलिचहारुगङ्गालसद्बालबालेन्दुकण्ठे भुजङ्ग चलत्कुण्डलं शोभ्रनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालुं मृगाधीशचरमाम्बरं मुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि प्रचण्डं प्रकष्टं प्रगल्भं नरपरेशम् अखण्डम् अजं भानुकोटिप्रकाशं त्रयः शूलनिर्मूललं शूलपाणिं भजेऽहं भवानीपतिं भावगम्यं कलातीतकल्याणकल्पान्तकारी सदा सज्जनानन्ददाता पुरारी चिदानन्दसन्धो अमोवापहारी प्रसीदः प्रसीदः प्रभो मन्मथारी न यावत् उमानाथपादारविन्दं भजन्ति यलोके परे वा नराणं न तावत् शुकं शान्तिसन्तापनाशं प्रसीदः प्रभो सर्वभूतादिवासं न जानामि योगं जपं नैव पूजां नतोऽहं सदा सर्वदा सम्भुतोऽभ्यं जरा